वायुपुराणम् पूर्वार्धम् द्वाविंशोऽध्यायः कल्पसंख्या निरूपणम् ऋषय ऊचुः अत्यद्भुतमिदं सर्वं कल्पानान्ते महामुने रहस्यं वै समख्यातं मन्त्राणां च प्रकल्पनम् न तव विदितं किञ्चित् त्रिषु लोकेषु विद्यते तस्मात् विस्तरतस्सर्वाः कल्पसंख्या ब्रवीहीनः वायुर्वच अत्र वा कथयिष्यामि कल्पसंख्यां यथा तथा युगाग्रं च वर्षाग्रन्तो ब्रह्मण परमिष्टिनः एकं कल्पसहस्रन्तो ब्रह्मणोऽब्धप्रकीर्तितः एतदष्टसहस्रन्तो ब्रह्मणस्तद्युगं स्मृतम् एकं युगसहस्रन्तो सवनं तत्प्रजापतेः सवनानां सहस्रन्तो द्विगुणं त्रिवृतं तथा ब्रह्मणस्थिते कालस्य चैतत्सर्वं प्रकीर्तितं तस्य संख्यां प्रवक्ष्यामि पुरस्ताद्वै यथाक्रमम् अष्टाविंशतिर्ये कल्पा नामतः परिकीर्तिताः तेषां पुरस्ताद्वक्ष्यामि कल्पसंज्ञां यथाक्रमम् रतन्तरस्य साम्नस्तु उपरिष्टान्नि बोधत कल्पान्ते नामधेयानि मन्त्रोत्पत्तिश्च यस्य या एकोनविंशकल्प विज्ञेय श्रुतलोहितः यस्मिंस्तत् परमध्यानम् ध्यायतो ब्रह्मणस्तथा श्वेतोष्णीशश्वेतमाल्यः श्वेताम्बरधरशिके उत्पन्नस्तु महतेजाः कुमारपावकोपमः भीमं मुखं महारौद्रं सुघोरं श्वेतलोहितम् दीप्तं दीप्तेन वपुषा महास्यं श्वेतवर्चसम् तं दृष्ट्वा पुरुष श्रीमान् ब्रह्मा वै विश्वतोमुखः कुमारं लोकधातारं विश्वरूपं महेश्वरम् पुराणपुरुषं देवम् विश्वात्मा योगिनां चिरम् ववन्दे देवदेवेशं ब्रह्मालोकपितामहः हृदि कृत्वा महादेवं परमात्मानमीश्वरम् सद्यो जातं ततो ब्रह्म ब्रह्मा वै समचिन्तयत् ज्ञात्वा मुमोच देवेश पृष्टोहासं जगत्पतिः ततोऽस्य पार्श्वतः श्वेता ऋषयो ब्रह्मवृक्षसः प्रादुर्भूता महात्मानः श्वेतमाल्यानुलेपनाः सुनन्दनन्दकशस्वैव विश्वनन्दोक्तनन्दनः शिष्यास्ते वै महात्मानो यैस्तु ब्रह्म ततो वृतम् तस्याग्रे श्वेतवर्णावः श्वेतनामा महामुनिः
विजज्ञेतमातिजायस्माज्जज्ञे नरस्वसो तत्र ते ऋषयः सर्वे सद्यो जातं महेश्वरम् तस्माद् विश्वेश्वरं देवं ये प्रपश्यन्ति वैद्विजाः प्राणायामपरायुक्ता ब्रह्मणि व्यवसायिनः ते सर्वे पापनिर्मुक्ता विमला ब्रह्मवर्चसः ब्रह्मलोकमतिक्रम्य ब्रह्मलोकं व्रजन्ति च वायुर्वच ततस्त्रिंशत्तमकल्पो रक्तो नाम प्रकीर्तितः रक्तो यत्र महतेजा रक्तवर्णमधारयत् ध्यायत पुत्रकामस्य ब्रह्मण परमिष्टिनः प्रादुर्भूतो महातेजा कुमारो रक्तविग्रहः रक्तमाल्याम्बरधरो रक्तनेत्र प्रतापवान् सतं दृष्ट्वा महादेवं कुमारं रक्तवाससं ध्यानयोगं परं गत्वा बुभुदे विश्वमीश्वरं सतं प्रणम्य भगवान् ब्रह्मा परमयन्त्रितः वामदेवं ततो ब्रह्मा ब्रह्मात्मकं व्यचिन्तयत् एवं ध्यातो महादेवो ब्रह्मणा परमिष्टिना मनसा प्रीतियुक्तेन पितामहमथाब्रवीत् ध्यायता पुत्रकामेन यस्मात्तेऽहं पितामहः दृष्टपरमया भक्त्या ध्यानयोगेन सत्तमा तस्माद्ध्यानं परं प्राप्य कल्पे कल्पे महातपाः वेत्यसे मां महासत्त्वलोकधातारमीश्वरम् एवमुक्त्वा ततः सर्वः अट्टहासं मुमोचः ततस्तस्य महात्मानश्चत्वारश्च कुमारकाः स्तम्भभूवर्ममाहात्मान् नो विरेजुःशुद्धबुद्धयः विरजस्वविवाहश्च विशोको विश्वभावनः ब्रह्मण्या ब्रह्मणस्तुल्य वीराध्यवसायिनः रक्ताम्बरधरा सर्वे रक्तमाल्यानुलेपनाः रक्तभस्मानुलिप्ताङ्गा रक्तास्य रक्तलोचनाः ततो वर्षसहस्रान्ते ब्रह्मण्या व्यवसायिनः गृणन्तशशव महात्मानो ब्रह्म तद्वामदैवकम् अनुग्रहार्थं लोकानां शिष्यानां हितकम्यया धर्मोपदेशमखिलं कृत्वा ते ब्रह्मणा स्वयं पुनरेव महामदेवं प्रविष्टा रुद्रमव्ययम् येऽपि चान्ये द्विजश्रेष्ठा यञ्जाना वाममीश्वरम् प्रपद्यन्ते महाद्यं तद्भक्तास्तत्परायणाः ते सर्वे पापनिर्मुक्ता विमला ब्रह्मवर्चसः रुद्रलोकं गमिष्यन्ते पुनरावृत्तिदुर्लभम् एते श्रीमहापुराणे वायुप्रोक्ते कल्पसङ्ख्यानिरूपणं नाम
द्वाविंशोऽध्यायः।